सुस्वागतम। नमस्कारः महोदय। नमस्कारः महोदय। नमस्कारः महोदय। प्रार्थना। नमस्कारः। मा सद्गमय सोमा ज्योतिर्गमय ज्योतिर्मामृतंगमय शांति शांति शांति। ओम सहना भवतु सहनौ भुनक्तु करवावहै तेजस्वी नावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। और कैसा प्रैक्टिस अभ्यासः कथम् आसीत्? गणमध्ये अभ्यासः कथम् अस्ति? उत्तमस्ति। अहं सम्यक् अस्मि। हाँ, भवती सम्यक् अस्ति। भवत्याः अभ्यासः कथं चलति? भगिनी अभ्यासः सम्यक् चलति। Nitya भगिनी, when you are talking, I am talking you. Why you are putting audio off? You should response. बोलो. Are you importing something from mother and other people around you? Then why you are muting? No response. Okay. Other people. अभ्यास सम्यक् चलति वा? आम् आम् सम्यक् चलामि। प्रतिदिने किञ्चित् कालं सम्भाषणं करणीयम्। Around 50 minutes at least. 15 निमिषं पर्यन्तं प्रतिदिने संस्कृत सम्भाषणस्य अभ्यासं करणीयम्। प्रतिदिने एव without weekend. सोमवासरतः शुक्रवासरपर्यन्तं प्रतिदिने 15 निमिषं संस्कृतेन सम्भाषणं गणमध्ये एव करणीयम्। आम् ओके। आम् अच्छा, जनद्वयम् एव आगच्छतु मञ्चस्य उपरि। ओपनर बैट्समैन अंजु। अंजु भगिनी एंड अंजु भगिनी के साथ कौन है? नैना जैत। नैना। ओके, नैना अंजु भगिनी। बताओ नेक्स्ट स्नेह नाम अंजु भगिनी एंड बोलो भाई, नाम बताओ। नमस्कारः भगिनी। नमस्कार अंजु भगिनी। अस्ति। भवती कथम् अस्ति? अहं सम्यक् अस्मि। सम्यक् अस्मि। भवती कुत्र वसति? अहं लुधियाने नगरे वसामि। लुधियाना नगरे। भवती त्वं दिल्ली वसामि। अहं गुरुग्राम नगरे वसामि। गुरुग्रामे वसामि। गुरुग्राम नगरे वसामि। बोथ आर ओके। भवत्याः गृहे के सन्ति? मम गृहे माता पिता पुत्र पुत्री सन्ति। एवं husband, I don't know what you say. So
पत्नी पति भवत्याः पुत्रस्य नाम पति किम्? अहं पुत्र सई नेटवर्क इशू है शायद। किसका? नैना पत्नी। नैना बहनी वीडियो ऑफ करो तो, कैन यू स्विच ऑफ योर वीडियो? Yeah. Now I'm audible? Continue, Yes. will give the feedback. Yes. Continue. Audible. Okay. भवत्याः पुत्रस्य नाम किम्? मम पुत्रस्य नाम संयम अस्ति। संयमः। संयमः अस्ति। Okay. भवती मम गृहे आगच्छतु। आम्। आगच्छति वा? आगच्छति वा? आम्। आम्। Or you can ask directly, मम गृहम् आगच्छतु. स्वागतं भगिनी। सुस्वागतं भगिनी। नेटवर्क इशू है। Hello, Vahini, can you hear me? Now audible. Yes. Okay. क्लियर वॉइस नहीं आ रही है आपकी। भवती त्वम हरितवस्त्रः अति सुन्दरमस्ति। Your green color clothes are very beautiful. धन्यवादः। परम् एतत् कृष्णस्य वर्णः। Oh, sorry. But it's looking green. नामलिखनं करयति भगिनी एतत् मस्तकम् अस्ति वा? कुर्वति न, एतत् ललाटम् अस्ति। ललाट अस्तु। ललाटम् अस्तु। अस्ति अस्तु आपके लिए। कुर्वतः कुर्वतः त्वं गृहे भवत्याः गृहे सङ्गणकम् अस्ति वा? भवत्याः गृहे सङ्गणकम् अस्ति वा? सङ्गणकम्। Okay, another 2% come. I think some connectivity issue, something. We are not sure what is happening. धन्यवादः भगिनी, पुनः मिलामः। धन्यवादः। Another 2%. Just communicate, don't break the communication. Vijay, Nobody listen, even I don't know what I'll talk about. Imi sir. Namaskara Ananta Vijay Mahodaya. Namaskaram Vijay Mahodaya. Katham asti Bhavan? Aham samyakam asmi. Samyak. Samyak asmi. Katham bhavatah katham asti. Bhavan. Bhavan katham asti. Aham samyak asmi. Dhanyavadaha. Bhavan Bhavan kutra karya karoti? Aham vaidya. Kim karya karoti? Aham vaidya karyam karoti. Mahodaya adhya tennis krida
पश्यति वा? न अहं न पश्यति न अहं पश्यति न पश्यति न न पश्यामि। पश्यामि न पश्यामि आद्य टेन्निस् क्रीडा अन्तिम परीक्षा बहु आकर्षकम् उत्तेजकम्। ओहो नडा समुचितं सम्यक् 11 टाइटल विजयति। अत्युत्तमम्। स्वल्प भवान् आहारं भवतः गृहे कारयानम् अस्ति वा? आम्, मम गृहे 2 कार्यानं सन्ति। कार्यानौ 2 कार्यानौ कार्याने सन्ति। कार्याने कार्याने सन्ति। कार्याने एक कार्यानं विद्युच्च कार्यानं। भवत्या गृहे किं कार्यानम् अस्ति? मम गृहे एक कारयानम् अस्ति। अहं कार्यालये कार्यायाने गच्छामि। अहं कार्यानं कार्यालये प्रतिदिनं गच्छामि। भवतः कार्यालय समीपे अस्ति दूरम्? आम्, अति समीपे अस्ति। मम कार्यालयः बहु दूरम् अस्ति। 7 mile, I don't know what to say, miles. So भवान् भवतः गृहे के सन्ति? मम गृहे प्रस्तुतं मम पत्नी अस्ति। पुत्री दूरं न्यूयॉर्क नगरे अस्ति। भवान् मम गृह आगच्छति वा? मम गृहम् आगच्छति वा? अवश्यं। ग्रीष्मकाले आगच्छति। आगच्छामि। धन्यवादः महोदय। धन्यवादः। पुनर्मिलामः। धन्यवादः अनंत विजय महोदय। पुनर्मिलामि विजय महोदय। पुनः मिलामः। Okay, अस्तु। Another 2% quickly. हाँ जी। Participate. Only the participate.
जी रोहित महोदय नमस्कारः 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 रवि महोदय। रोहितद्वयं किं वर्णं कारयानम् अस्ति? किं सॉरी किं वर्णं कारयानम् अस्ति? What color is your car? मम कार्यानं कृष्णं वर्णम् अस्ति। भवान् कुत्र वसति? भवतः गृहे रवि महोदय कुत्र वसति? अहं बाल्टिमोर् नगरे अस्ति। वसामि वसामि अहं बाल्टिमोर् नगरे वसामि। yesterday things what happened, your Shasti Vibhaktika possessive case expressing the relationship, that is more important now. Yes, so Yesterday things tasya etasya kasya patni sita रवि महोदय रवि महोदयः भवतः रवि महोदय के सन्ति? गृहे के सन्ति? मम गृहे पत्नी सन्ति। और कौन? मम गृहे मम पत्नी मम पुत्रः सन्ति। ओके। मम पुत्रस्य नाम भवतः पुत्रः किं करोति? मम पुत्रः कैलिफोर्निया वसामि। तस्य नाम किम्? मम पुत्र नाम रोहित। पुत्रस्य बोलिए। मम पुत्रस्य नाम रोहित। मम पुत्रस्य नाम रोहितः। मम पुत्रस्य नाम अर्जुनः। सः किं करोति? सः छात्र अस्ति। सः छात्रः अस्ति। उत्तमम्। मम पुत्रः वैद्यः। मम पुत्री नाम दिव्या। मम पुत्री नाम will study now, no problem. You can talk putri now, no problem. रवि महोदय किम् उद्योगं करोति? अहं वैद्यः। अहं वित्तकोश कार्यालयम् अधिकारी। Means it means I am an officer at a bank. कस्य कार्यालयस्य विद्युत अधिकारी भवान्? कस्य कार्यालयस्य?
कस्य Uh, कार्यालयः कस्य कार्यालयस्य अधिकारी भवान् where, Kas is where, right? Mhm. Uh, ne- Right now we have made one or two example. He said my son name is Rohita somebody. No, he tell no. After that I asked, so Hakim Karoti. Then he said my son is staying in California, some other place. Then I said Tasya Nama Kim. Just now you have done the exercise, no? Yes, correct. Yes. Catch So- it, catch. What's the question? Sorry. Once again, who is speaking? Rohit. Rohit Mahodaya. हाँ, अच्छा. Rohit Mahodaya. भवतः पुत्रस्य नाम किम्? Mama putrasya nama Arjunah. अर्जुनः. सः किं करोति? Saha chhatra asti. तस्य विद्यालयः कुत्र अस्ति? Tasya vidyalaya samipe asti. Getting? So tasya clear हो गया, सह clear हो गया. Like in application only get clear, right? Always you see the opportunity, create the opportunity, imaginary opportunity. You need to have any kind of perfect imaginary situation through which you can apply and your application will get cleared. मम पुत्रस्य नाम रोहितः सः विद्यालये पठति तस्य विद्यालयः मम गृहस्य समीपे अस्ति. This is your reach or not? Tell me. Yes. Where you stay? Boston. Where? कहाँ रहते? Jersey City Nagare. Jersey. Jersey Nagare. Jersey नगरे. अहं जर्सी नगरे वसामि. मम पुत्रः अपि मया सह वसति. सः छात्रः अस्ति. तस्य विद्यालयः मम गृहस्य समीपे अस्ति. This much you know very well. Yes, And you yes. can very well talk. Just imagine if you talk this much, that means you know Sanskritam, no? We have about to complete 50% course, not completed, and you start talking this level. Not bad, no? Hold Yes. it. All of you, my request, hold. जबरदस्त hold करके पकड़ना. Oh, नहीं तो निकल जाएगा. You hold. See, it is tendency. Human psychology work that way. You know that. The moment you hold, that fellow will rigid, robust, and grow. This skill is like that. You don't hold, you start melting and diluting. The nature of skill is like this. Now in creation state, no, in that stage you need to hold very tightly. अभी solidification नहीं हुआ, easily will melt and evaporate. ऐसा नहीं है. Hold कीजिए and realize that you all are speaking well. Start. बंद करना, वो पीछे पीछे back gear नहीं चलेगा. Like Rohit Mahodaya is one of the very lovely batsmen. Once upon a time, our time Gavaskar or something. But Gavaskar run नहीं करता था ना. Rohit Mahodaya is taking care both. Courageous, not out. At same time, century कुछ होता है. तेंदुलकर स्टाइल का, हाँ? ठीक है. उत्तम. ऐसा करके तस्य, इत्यस्य ये सब यूज करना. Okay. Is there any other 2% want to come? Let us see. धन्यवादः रोहित महोदय. And who came? Ravi Mahodaya. Ravi महोदय. हाँ. Dhanyawad. धन्यवादः. Okay. Another 2%. The participant can let time goes. Doesn't matter. By knowing too much information, what they use. Start talking a little, it will spread. Sulochana. And Aradhita. उत्तमं जोडी. Good. Namaskara Bhagini. नमस्कारः. कथमस्ति भगिनी? Aham samyak asmi. Kathamasti Bhagini. अहमपि सम्यक् अस्ति. You can ask Bhavati katham asti. Very specifically, how are you? Yeah. Bhavati katham भवती asti. कथम् अस्ति? Aham samyak asmi. Bhavati kutra vasati. अहं मुम्बै नगरे वसामि. भवती कुत्र वसति? Aham Delhi nagare vasami. Bhavati gruhe ke santi.
भवत्याः मम गृहे हाउ भवति आपका घर में आप क्या हर जगह में आप आपका आपको सब एक ही टाइप का है क्या डबल है ना भवत्याः भवत्याः गृहे के सन्ति मम गृहे मम पुत्र स्नुषा तथा मम पौत्री सन्ति पौत्री च सन्ति पौत्री च सन्ति भवत्याः गृहे के वसति के वसन्ति भवत्याः गृहे के वसन्ति मम गृहे मम जननी मम पिता अस्ति उत्तमं सुखी परिवार लघु परिवारः सुखी परिवारः धन्यवादः महोदय अग्रे धन्यवादः समथिंग तस्य तस्य दैट षष्ठी विभक्ति पॉजिटिव केस उसको यूटिलाइज करना बहुत जरूरी है एतस्य मम लेखनी तस्य वर्णः हरितः एषा स्त्रीलिंग एषा मम लेखनी एषा मम लेखनी एतस्य वर्णः हरितः एतस्य वर्णः नहीं विल कम टुडे स्त्रीलिंग है ना विल कम आफ्टर फ्यू मिनट्स ये पुल्लिंग यूज करने से अच्छा है जी लेखनी है लेखनी इज पुल्लिंग स्त्रीलिंग और नपुंसकलिंग स्त्रीलिंग हाँ बोलेगा स्त्रीलिंग टुडे विल गेट क्लियर या लेखनी you know that already na nadi nadi you know already yeah you already know apa भवत्याः नगरे किं भवत्याः नगरे कः कस्या नदी अस्ति नगरे का नदी प्रवहति का नदी अस्ति हाँ भवत्याः नगरे का नदी अस्ति मम नगरे यमुना नदी अस्ति भवत्याः गृहे द्विचक्रिका अस्ति वा मम गृहे द्विचक्रिका अस्ति कः द्विचक्रिका चालयति मम पुत्र द्विचक्रिका चालयति तस्य नाम किम् तस्य नाम प्रसाद प्रसादस्य द्विचक्रिका कुत्र अस्ति प्रसादस्य द्विचक्रिका वाहनशाला में अस्ति वाहनशालायाम् अस्ति उत्तमं भगिनी संस्कृत पंडिता इति धन्यवादः see भगिनी after षष्ठी विभक्ति no you talk up to this extent I was little restricting now whoever having whatever background please start using मम पुत्रस्य द्विचक्रिका कृष्णवर्ण अस्ति so earlier I was telling initially around 3 classes 3 to 6 classes थोड़ा wait करना but now you are free little you careful now Vartaman Kala we are going no don't bring future tense and present tense immediately like too much difference don't bring nearby things whatever no you start using so that your expansion will be there आपका expansion होना चाहिए ना those having background little good so initial 15 days they will feel little bad I don't allow me what will happen to me I'm not going to learn anything it is only more pure beginner not like that after 2 weeks you are free now to use whatever you feel ठीक है in your group also do same thing and now people already got oriented towards Sanskritam no they will catch they pick up and they will follow also nothing to it एषः मम दूरध्वनिः तस्य वर्णः कृष्णः आराध्य भगिनी
कस्य Yes, sir. पुत्री आराधिता? अहम संगीता पुत्री. कस्य? जनकस्य नाम. कस्य पुत्री? Only one person is there in the world. My mother's name. You are asking my mother's name. No. No, no, Kasya. no, no. How? Pita. Your mother Janakasya. is a boy or Pita. girl? Sorry. Kasya. I ask Kasya. Kasya putri Tell your father's Aradhita. name. अच्छा. Hmm. अहम स्वामी दास पुत्री. Swami dasasya पुत्री. putri Aradhita. Uttamam. Like that, deliberately you have to use tasya, etasya, kasya. If you do not use deliberately, it will not come. ओ ऐसा आएगा, धीरे स्लो होके डिम होके बैटरी चार्ज भी नहीं होगा, निकल जाएगा. So you have to continuously charge. Life will move. So Okay. forcefully you have to use. अच्छा. तव जननी का अस्ति? भवत्याः जननी का? भवत्याः जननी का? मम जननी शिक्षिका अस्ति. हाँ, शिक्षिका अस्ति. तस्याः नाम किम्? तस्याः नाम किम्? मम जननी नाम संगीता. Okay. अस्तु. मम जनन्याः नाम. Quickly, when both of you close it. मम जनन्या नाम संगीता. Close it. धन्यवादः. पुनः मिलामि. धन्यवादः भगिनी, पुनः मिलामि. Okay. So where we अच्छा, ये पुलिंग visible now? Yes sir, visible. Yes sir, visible. रामः रामस्य, देवः देवस्य, सः तस्य, एषः एतस्य, कः कस्य. अहम क्या? Possessive, षष्ठी व्यक्ति, relationship. अहम बोलो जी. अहम मम. मम के लिए क्या आपको इतना साधना करना पड़ेगा भाई? भवान भवतः. भवत्याः. ओके. भवतः भवत्याः. हाँ, भवान भवतः. अच्छा, ठीक है. We have seen yesterday. We have seen Nampushalinga also, correct? Yes sir. Yes. Yeah. Nampushalinga and these two are same. As you know, this both are same. क्या था वो? पुष्पम पुष्पस्य. फलम फलस्य. ना, ये थोड़ा गड़बड़ है भैया. गृहम गृहस्य. Oh, open with some other ways. Okay, phalam phalasya, gruham gruhasya, na, tat tasya, etatasya, kimpasya. That we have seen. Now we'll go to Strilinga. And samaya you have seen yesterday, no? Yes sir. Yes sir. Samaya, okay. Minutes we need to discuss today. Na? We have told quarter past, half past, na? Yes sir. That is over. Yes sir. ठीक. After a little while, you will go to Samaya. अच्छा. Sir, time also we have covered. Time पूरा cover नहीं हुआ ना? पूरा हो गया क्या? Sir, नहीं sir, पूरा नहीं होगा. Sir, time we started, sir, but we didn't complete it fully. Okay. In time, there are two sheets, sir. One sheet we completed and second sheet we should complete. Sir, there only second sheet of the time, sir. Up still. Okay. 36th one, I think. Sir. You can. What is time now?
इदानीं समयः कः? 8 पादोन नवम No, exact time tell. Exact. इदानीं पादोन नववादनम सपाद दशवादनम नववादनम पादोन नववादनम ओके बड़ा खतरनाक है सपाद not a problem. Yesterday did we discuss about time completely? 5 minutes, 10 minutes, 7 minutes we can able to tell. No, sir. No, only sapada completed sapadavadanam padona vadanam. We completed up 15 and 45. Vidika Bhagini, why you are bringing all complicity? Everybody saying only we have completed quarter past, half past like that, na? Yeah, quarter, Then three Vidika quarter Bhagini, why you are and bringing other things? past. Don't bring confusion, please. Okay. So Yes, sir. we'll come to time after a little while. Right. So ये जो है स्त्रीलिंग. Okay. Anything related to Sita? Sitayaha pati Ramah. Valayaha Snehitaha Gopalaha. Similarly, Pakasalayaha Chulli. और क्या? सेविकायाः कृपा सेविकायाः कार्यम. और कौन? कविता का छंद लिखेंगे. कवितायाः छंदः. Getting me? yeah, yes sir. Make the sentence now. Not sentence, only the words like sthalika, sthalikaya. Convert to possessive case. Sashti Tinike ajam ambayah malayah Sitayah. Sitayah. latayah petikayah Panchalikayah. mapikayah Adhanikayah. nidanikayah त्रिचक्रिकायाः Nokaya. हो गया? अच्छा. Now Yes, sir. make the sentence now. Okay, sir. पति रामः राधायाः पति शंकरः कृष्णः रामकृष्णाय शारदा शारदायाः कौसल्यायाः पतिः पतिः रामकृष्णः कौसल्यायाः पिता पतिः दशरथः दशरथः
दशरथः पत्नी कौसल्या कौसल्यः दशरथस्य पत्नी शारदा पत्नी शारदाः शंकराय पत्नी उमा कारयः पत्नी उमा कृष्णाय पत्नी कृष्णायः राधा पत्नी राधा रामाय कृष्णस्य सीता कृष्णस्य पत्नी दशरथस्य कृष्णस्य पत्नी रुक्मिणी दशरथस्य पत्नी कौसल्या ओके Sir, जोर बोलो my sister also wants to participate. why you switch up audio immediately without completing the communication? Okay, sir. What? Okay, sir, you communicate why you are touching your audio. I don't. Imi Mahodaya audio is indicating here, not yours, but same place. Something wrong. I don't know. Bolo Didipya. Now your name has come. Didipya, bolo. You're telling something? Yes, sir. What? I'm asking that my sister wants to participate. Can she? Why not? You have Okay, to call everybody your family. Why sister only? Okay, sir. Call everybody. Who is prompting? Your mother or sister? I want to catch. Who is troubling you in the class? Call your sister. She's here only, sir. Yes. Sister G, baat karo. Can you make the sentence? Attempt right now. Don't worry, last class, this class, I am not new, old. Forget all these things. Straight talk. Rama. Rama. So you want to talk something else or making sentence? Can you make sentence? Sentence. Have this and then add this. Radhaya Patiha Krishna. Okay. क्या हो गया? Okay. Yes. Other people. Communication क्या हो? शारदायाः पति रामकृष्ण रामकृष्णस्य पत्नी शारदा कौसल्याः पतिः दशरथः. No, tell me the first sentence. First sentence. Sita. रामस्य पत्नी सीता दशरथः पत्नी कौसल्याः Uma. Vidipya Bhagini. Take Sita. Okay, Make the sir. sentence. सीतायाः पतिः रामः. Sitayaha. You said na? Yes, sir. Similarly, Kausalya, what will happen? रामस्य कौसल्यायाः पत्नी सीता पतिः दशरथा. Kausalyaha Patihi Dasaratha. Uttam. Acha. Now, make the sentences. Okay, sir. You Table. have a little difficult in. Okay. शाखायां पत्रम् अस्ति शाखायां पत्रम् अस्ति शाखायाः बहुपत्रम् अस्ति शाखायाः पत्रं हरितः अस्ति शाखायाः अनेकं पत्रं हरितः अस्ति उत्पीठिकायाः चतुष्पादं सन्ति उत्पीठिकायाः पादः चत्वारः सन्ति
सिक्तवर्तिकायाः सिक्तवर्तिका प्रकाशः What you do, you tell your name. Sir, please, Bhagini. You tell your name, then make a sentence. Then another person will come. Tell your name and start. That's better. श्रीलता सिक्तवर्तिकाः वर्तिकाः प्रकाशकः सुलोचना सीतावर्तिकायाः मन्दप्रकाशः अस्ति सिक्तवर्तिकायाः मन्दप्रकाशः अस्ति उत्तमम् सदेदिप्या तालायः कुञ्जिकाः अस्ति कुञ्चिका अस्ति तालायाः कुञ्चिका अस्ति तालायः कुञ्जिकाः अस्ति विजयः सिक्तवर्तिकायाः प्रकाशः देदीप्यमानम् अस्ति सुलोचना सरलास्य अनुजा विमला सरलायाः अनुजा विमलः उत्तमम् अंजु ज्येष्ठायाः पुत्रः विद्यालयं गच्छति विद्यालयं नहीं I said so many Vidyalayam. times don't use Vidyalayam. Vidyalaya law means law Vidyalayam. whatever mention read that otherwise it will be total Vidyalaya बोल के there is no word in Sanskritam I do not know or there could be some other word not known to me the meaning will be totally different otherwise विद्यालयं कभी उल्टा पुल्टा नहीं करना हाँ जी विजयः दशरथस्य ज्येष्ठायः पुत्रः रामः this is Jesta Dasarathasya Jesta means what it will be strilinga na so Jesta वाला Jestayaha Jestayaha putraha यवनिकाः suppose I have two daughters हरितमस्ति I have two daughters so I'll tell मेरा बड़ा बेटी का ना उसका प्रोग्राम है कॉलेज में तो क्या बोलेगा मम ज्येष्ठा I have two daughters ज्येष्ठायाः विद्यालये महाविद्यालये कार्यक्रमः अस्ति लगे ज्येष्ठायाः कोई लेडी है comparing and somebody is elder there you can use ज्येष्ठा ज्येष्ठायाः पुत्रः अत्र नास्ति सपोज वन बहू वो बोलता है कि मेरा ज्येष्ठ का पुत्र इधर नहीं रहता है मतलब मेरा हस्बैंड का बड़ा भाई का जो बेटी जो वाइफ है हाँ वो वाइफ का पुत्र इधर नहीं रहता है Okay, sir. So, Dedipya, can I tell? बालिकायाः नामः हासिनी बालिकायाः नाम हासिनी नाम खाली नाम जो भी नाम हासिनी नाम not नमः why you say नमः नाम नाम नितिन सनुषायाः कंकणं सुंदरम् सुनुषायाः कंकणं सुंदरम् अस्ति make sentence how big sentence make how decent sentence make how interesting sentence make that much benefit you get so you please सुलोचना यवनिकायाः वस्त्रं शुभ्रम् अस्ति अनीता छुरिकाया तक्षम् उत्तम अस्ति तक्ष्यम् छुरिकाया तक्ष्यम् उत्तम अस्ति सर आराधिता अग्निपेटिकाया अनेकम् अग्निशलाका अस्ति अग्निपेटिकायाः अनेकम् अग्निशलाका अस्ति अनेकाः अग्निशालकाः सन्ति
Vachana, vachana, linga, linga, match kilkonno. Visheshana pada for adjective. You need to match the linga and vachana. You saying Sundaraha Balakaha, both are pulling a kavachana. Right? You say lot of beautiful girls are playing. What do you say? Sundaraha Balikaha Kridanti. There it is Strilinga Bahuvachana. So Visheshana pada adjective also has to be and then Strilinga and Bahuvachana. You have to take care. Okay, sir. सर नितिन दिनपत्रिकास्य वार्ता रोचक असति See Dinapatrikasya. Now we are in Strilinga and we are using Akara Sabda. Sitayaha, Sakhayaha. दिनपत्रिकायाः वार्ता रोचक असति Ruchisila Asti. रुचिशील विजयः वार्तायाः विषयः कः महोदय? वार्तायाः विषयः कः? What is the subject of the news? वार्तायाः विषयः राजकीयम् अनंत विषयः अनंत विजय वार्तायाः विषय राजनीति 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 then विजयः छुरिकायाः तैक्षणम् उत्तमम् तीव्रम् उत्तमम् उत्तमम् अस्ति now okay this is your done. Okay now महिला अस्ति वा? महिला अस्ति. महिलायाः अङ्गुलीयकम् अस्ति वा? आम् महिलायाः अङ्गुलीयकम् अस्ति. कस्याः अङ्गुलीयकम्? महिलायाः अङ्गुलीयकम्. तस्याः अङ्गुलीयकम्. सा तस्याः. एषा एतस्याः. अनका कस्याः. See one shloka, very famous shloka mantra. रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय सीतायाः सीतायाः पतये नमः सीतायाः क्या है वो? व्हाट इज सीतायाः? सीतायाः मतलब सीतास्पति रामा को नमन करते हैं. मतलब सीता के पति राम को नमस्कार करते हैं. नहीं डायरेक्टली गो टू सीतायाः. I'm asking only one word. सीतायाः. सीतास्पति of Sita नहीं of Sita that will catch of Sita. सीतायाः pati the husband of Sita, right? That is the requirement. Here it is how to instantly correct it. So one OS to other OS it is creating problem. Nadi nadyaha bhavati bhavatyaha. Okay. Nadi nadyaha bhavati bhavatyaha. Here bhagini bhaginyaha. Lakshmi Devi Lakshmi Devyaha. So all overlapping. Difficult. Okay, now Strilinga, we are going to another Sabda. We are going to another Sabda. What is that? Nadi Sabda. Dirghikara Nadi Sabda. And how the Sashti Vyakti Rupa? Nadi, Nadyaha. Nadyaha. वेलनी वेलनी वेलन्यः पुष्पाधानी पुष्पाधान्यः कर्तारि कर्तार्याः बाष्पस्थाली बाष्पस्थाल्याः विद्यार्थिनी विद्यार्थिन्यः दर्वी दर्व्याः दर्व्याः द्रोणी द्रोण्याः
चषकाधनि चषकाधानि चषकाधान्यः चस्का again चस्का कहाँ से घटी आया? घट्या करके बैठा हूँ जी भगनी जिंदगी भर चस्का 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 चटका नहीं बोलना चटका नहीं बोलना चषकाधानि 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 चस्का नहीं यार चस्का सौ लिखा अस क्यों बोल रहे हो? चषकाधानि इतना बार मैं बोल रहा हूँ 6 महीने से। धान्यः that is sh घटी घट्याः घटी घटियाः धन्यः दूरदर्शन घट्याः जंगमा दूरवाणी जंगमा दूरवाण्यः जंगमा जंगम दूरवाणी दूरवाण्यः सम्मार्जनी सम्मार्जन्यः कूपी कूप्याः अंगुली अंगुल्यः गायत्री गायत्र्याः गायत्र्यः लक्ष्मी लक्ष्मी लक्ष्मीदेव्याः देव्याः other people please mute, those are not participating yaar. Those are not participating. How many people are putting audio on? अन्नपूर्णा भगिनी So many people. Now you come forward. लेखनी लेखन्याः लेखनी देव्याः लेखनी लेखनी माशी Make some लेखन्याः मशी लेखन्याः मशी Make some मश्याः कूपी Okay, make this sentence and come back. कूप्याः Can you make the sentence now? वाक्य कुं- होना चाहिए. कुन्तीयः कुन्ती पत्नी पाण्डुराजाः पाण्डुराज कुन्तीयाः पति पाण्डुराजः वासुदेवः देवक्याः पति देवकीयाः पति शिवः पार्वतीयः पार्वत्यः पतिः शिवः नलः दमयन्तयः पतिः नलः पति कर्णगै कोवलः कर्णज्ञः कोवलः कर्णज्ञः पतिः कोवलः कोवलयः कोवलयः कोवलः कन्नज्ञः कोवल्याः पार्वत्याः दमयन्त्याः कोवल्या देवक्याः कुन्त्याः. You got it? Now right to left, somebody, one person come forward. Everybody please move. Right to left come connection. Sir, can I get it? Yeah. Right to left. Okay. पाण्डुराजायः पत्नी No, you are not taking responsibility. कुन्तीः You are not taking responsibility. Another person come. अंजु इमि पाण्डुराजस्य पत्नी कुन्ती वसुदेवस्य पत्नी देवकी शिवस्य पत्नी पार्वती नलस्य पत्नी दमयन्ती कोवलस्य पत्नी Again same problem. दमयंती नहीं यार, मैं बोल रहा हूँ ना भैया. दमयन्ती You are not saying that. That word does दमयन्ती not exist in Sanskritam. Why you are not getting me? दमयंती माँ लिखा ना, देख के पढ़ो. आप क्या करते हैं? जो बोल के आ रहे हैं सालों से उसको बोल रहे हो. अरे अभी जो लिखा है पढ़ूंगा ना, उसमें क्या प्रॉब्लम? नलस्य पत्नी दमयन्ती कोवलस्य पत्नी कर्णगी. ओके. कण्णगी. अच्छा, इसको देखो कौन भगिनी आ रहे हैं अभी. हाँ भगिनी पूर्ण वाक्यम.
कप्याः लेखनी लेखन्यः मषी कृष्ण अस्ति मषीः carry on whatever like but don't take time. Okay, Anant Vijaya. लेखन्याः मषी कृष्णवर्णम्. लेखन्याः मसी कृष्णवर्णा. कृष्णवर्णा. मसी स्त्रीलिंग, so कृष्णवर्णा. मशीया कुपी. कुपीयः कुपीयवर्णा. कुप्याः वर्णः. कुप्याः वर्णा. बाष्पस्थल्याः बाष्पः. पार्वत्याः निवासा. द्रोण्याः जलम्. भवत्याः नाम. अंगुल्याः अंगुल्यकम्. गायत्रायः मंत्रा. काश्यायः महाराजा. पुत्र्यायः पुत्री. कावेर्यायः तीरः. नद्यायः प्रवाहः. ये बताया था आपने ना. Okay, but they are not made in sentence ba. Nadyah praha, putrah putri, after that gayatrah mantrah. They are not making sentence na. Don't make it dry, make it very vibrating, juicy करना है. बोलो बोलो जी, बोलिए. पार्वत्याः निवासः कैलासः अस्ति. परंतु इदानीं सः कैलासनगरे न वसति. भवत्याः नाम किम्? नाम नदी अस्ति, कावेरी नदी अस्ति. तस्याः उपरि किम् अस्ति? तस्याः उपरि मेघः चलति. तस्याः उभयतः किम् अस्ति? उभयतः वनानि सन्ति. See, one Vibhakti can see, one Shloka can see. You can see Valmiki Ramayana, 4th canto, 7th chapter का 19 श्लोक. किम तु यत्नस्तया मार्गे मैथिल्याः परिमार्गाणे राक्षसस्य च रुद्रस्य रावणाय दुरात्मनः च रुद्रस्य रावणस्य दुरात्मनः. Here how many total? 11. Out of 11, 4 is used for Shashti Vibhakti. But possessive case Shashti Vibhakti out of 11, 4. 40%. इतना प्राय है षष्ठी भय का, बहुत प्राय. ओके, तो उसका क्या रूप हो गया? सीता सीतायाः, पेटी पेटिकायाः, नदी नद्याः, जननी जनन्याः. सा और ऐसा एतस्याः कस्याः अहं मम भवती भवत्याः. सेंटेंस बनाना, जबरदस्त बनाना, को डर लगे. साथ
So all the three linga Shashti Vibhakti I can able to do. Prathama Shashti Vibhakti both can able to do, no? Sir, no? Yes, sir. Yes. Yes, sir. क्या है? Day 7, sir. प्रॉब्लम है वो इस चेंज में रिस्टार्ट करने का टाइम लगेगा दिस प्रॉब्लम सेविंग also. Meanwhile, can I sing a song, sir? Don't sing a song. अच्छा बोलो. भारतं भारतं भवतु भारतं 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 भवतु भारतं शक्ति समृतं युक्ति समृतं शक्ति समृतं युक्ति समृतं शक्ति युक्ति समृतं भवतु भारतं शक्ति युक्ति समृतं भवतु भारतं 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 भवतु भारतं शस्त्रधारकं शास्त्रधारकं शस्त्रधारकं शास्त्रधारकं शस्त्रशास्त्रधारकं भवतु भारतं शस्त्रशास्त्रधारकं भवतु भारतं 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 भवतु भारतं रीति संस्कृतं नीति संस्कृतं रीति संस्कृतं नीति संस्कृतं रीति नीति संस्कृतं भवतु भारतं रीति नीति संस्कृतं भवतु भारतं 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 भवतु भारतं कर्मनैष्टिकं धर्मनैष्टिकं कर्मनैष्टिकं धर्मनैष्टिकं कर्म धर्मनैष्टिकं भवतु भारतं कर्म धर्मनैष्टिकं भवतु भारतं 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 भवतु भारतं भुक्ति साधकं मुक्ति साधकं भुक्ति साधकं मुक्ति साधकं भुक्ति मुक्ति साधकं भवतु भारतं भुक्ति मुक्ति साधकं भवतु भारतं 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 भवतु भारतं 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 भवतु भारतं धन्यवादः महोदय श्रीलतायाः गायनं मधुरम् धन्यवादः भगिनी श्रीलता भगिनी मधुरं गायति धन्यवादः अतः महोदय तस्याः नाम श्रीलता okay अच्छा we have seen this na mouth part and leg part महोदय Yes, sir. Beside. and that color no we have finished colors finished sir. First color. Last time. Not the orange color. The dark straight line.
Chinlata Bhagini, Didippa Bhagini, please mute your audio. Mango. This translation, have you done this one? No, sir. See properly. No, sir, we didn't do. मुश्किल ही है यार. It's not increasing, not decreasing. It says it is a read-only mode. Very complex. Again, every place. इसके साथ भी compatible नहीं. खाली world talking about standardization. क्या standardization? Now it's somewhat okay. हाँ जी, start now. Saha is not here, he is somewhere else. Saha atra nasti, saha anyatra asti. अन्यत्र अस्ति. सः सर्वत्र नास्ति. सः कः? सः सर्वत्र नास्ति. सः कः? सीतायाः कुत्र अस्ति? सीतायाः अंगुलिक कुत्र अस्ति? अंगुलिकं अंगुलिकः कः? सीतायाः अंगुलिका अन्यत्र अस्ति. अत्र नास्ति. The river Kaveri is what we speak. Kaveri नद्याः जलं मधुरम् अस्ति. कावेर्याः नद्याः उपनदी भवानी अस्ति. भवानी अस्ति. सीतायाः पति सीतायाः पति कः अस्ति? सीतायाः पति कः? सीतायाः क्या बोले? पतिः. सीतायाः पति कः अस्ति? न कः? One person, please. So many tones. How I know who is talking? How I will deal? विजयः. हाँ, बोलिए. सीतायाः पति कः? पति ही कः? Okay. Next. जनकस्य माता का अस्ति. भाई जनकस्य माता किधर लिखा है? जनक है क्या? फादर्स मदर. अच्छा, फादर्स मदर. जनक. ओके. हाँ, जनकस्य जननी का. नेक्स्ट. रावणस्य पत्नी मंदोदरी. पत्नी मंदोदरी. मेघनादर्याः पुत्रस्य मेघनाद. मंदोदर्याः पुत्रः मेघनादः. Okay. Now, another one. Make it fast now. भारत देशस्य प्रधानमंत्री नरेंद्र मोदी. मातस्य नाम हो गया. One page changes means everything changes.
इंडियन स्टेट है क्या? मातायः माता कहाँ से आया? हेलो हेलो भाई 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 भाई, ये माता पिता मत करो, जनकः जननी, माता पिता जननी। चक्कर में फंस जाएगा। जननी जनन्याः जनन्याः जननी याः अत्र अस्ति। अत्र अस्ति। अस्ति किन्तु जनन्याः जनन्याः जनकः अन्यत्र अस्ति। अन्यत्र अस्ति। अन्यत्र अस्ति। कस्य कस्याः पत्नी ताः कस्य पति पति सा कस्याः पत्नी पति सः कस्य किं पतियः कः पतिः सा का पति किं किं रामस्य धनुः कुत्र अस्ति? रामस्य धनुः कुत्र अस्ति? रामस्य तत्र नास्ति। तत्र अस्ति। तत्र नास्ति। रामस्य बाणम् अत्र अस्ति। तत्र नास्ति। तत्र नास्ति। He is my friend, she is my सः मम एषः एषः मम जनकः एषः मम Everybody there one line. Mama. Tell your name and see whoever want to say your name and tell the sentence. Yes. एष विजय अनंत विजय एषः मम जनकः अस्ति। मम जनक अस्ति। तथा एषाः एषा मम जननी। सर नैना सः मम मित्रम् अस्ति। सा मम मित्रम् अस्ति। सा मम सखी अस्ति। सा मम सखी अस्ति। जल्दी few sentence only. पुत्र धीवरः गन्धर्व गन्धर्व कत्र अस्ति? राजकस्य गदरः कत्र अस्ति? कुत्र अस्ति? रजकस्य गार्दभः राजकस्य गरदः कुत्र अस्ति? What is washerman's? Where is washerman? Rajaka. Raja. There below that, no, it is there. Rajaka. Karta Sabda has been given. सुलोचना रजकस्य गर्दभः कुत्र अस्ति? विजयः भवतः पुस्तकं कुत्र अस्ति? देदीप्या जनकस्य पुत्री सीता। सीता भारतस्य जननी कस्य कः? भारतस्य जननी जननी पुल्लिंग और स्त्रीलिंग? जनक पुल्लिंग। जनकस्य भरतस्य जननी का? Next. What happened? Another two sentence. भरतस्य जननी का अस्ति? गणस्य एकत्र नास्ति। गणः एकत्र नास्ति। गणस्य भाई गणः
एकत्र नसती. Then Whose wallet is this? कस्य सुलोचना कस्य धनु धनकोशिकाः एषा कस्य धनकोशिकाः एषा. okay, next. Why kasya dhanakosaha? Why not kasyaha? Dhanasyutaha. Go to next sentence. कस्य धनकस्य. Next sentence जाओ भाई. Kasya darvi. पढ़ने के लिए नहीं होता. Whose ladder is that? Hello. Think about Dell instant. Etah kasya. एषस्य दर्विल अरे क्या गड़बड़ होता है. हाँ. ऐसा पलट. क्या? एतत् एषः धनस्यूतः. Whose? एषः धनसूतस्यः. Whose dhanasyuta is this? Okay. Kasya dhanasutah esaha or kasyaha dhanasutah esaha. You did not know, so put kasya. Next one, last sentence, make faster. तस्य अनंत विजय तस्य धार्वी सा अस्ति. जहां लिंग ठीक होता है वह लिंग होता है वहां पुल्लिंग लगाएगा. मम्मी यार मेरे पास नहीं आ रही. मम्मी म्यूट करो भाई. पापा मम्मी कहाँ है? अच्छा समय तक आएंगे. Please mute whoever shouting at home. You take responsibility to mute. Adhika.